श्री आञ्जनेय अष्टोत्तरशतनामावळि। ॐ आञ्जनेयाय नमः। ॐ महावीराय नमः। ॐ हनुमते नमः। ॐ मारुतात्मजाय नमः। ॐ तत्त्वज्ञानप्रदाय नमः। ॐ सीतादेवीमुद्राप्रदायकाय नमः। ॐ अशोकवनिकाचेत्रे नमः। ॐ सर्वमाय नमः। ॐ विभञ्जनाय नमः। ॐ सर्वबन्धविमोक्त्रे नमः। ॐ रक्षोविध्वंसकारकाय नमः। ॐ परविद्यापरिहाराय नमः। ॐ परशौर्यविनाशनाय नमः। ॐ परमन्त्रनिराकर्ते नमः। ॐ परयन्त्रप्रभेदकाय नमः। ॐ सर्वग्रहविनाशिने नमः। ॐ भीमसेनसहायकृते नमः। ॐ सर्वदुःखहराय नमः। ॐ सर्वलोकचारिणे नमः। ॐ मनोजवाय नमः। ॐ पारिजातद्रुममूलस्थाय नमः। ॐ सर्वमन्त्रस्वरूपवते नमः। ॐ सर्वतन्त्रस्वरूपिणे नमः। ॐ सर्वयन्त्रात्मकाय नमः। ॐ कपीश्वराय नमः। ॐ महाकायाय नमः। ॐ सर्वरोगहराय नमः। ॐ प्रभवे नमः। ॐ बलसिद्धिकराय नमः। ॐ सर्वाविद्यसम्पत्प्रदायकाय नमः। ॐ कपिसेनानायकाय नमः। ॐ भविष्यच्युतराननाय नमः। ॐ कुमारब्रह्मचारिणे नमः। ॐ रत्नकुण्डलदीप्तमते नमः। ॐ चञ्चलद्वालसन्नद्धलम्बमानशिखोज्ज्वलाय नमः। ॐ गन्धर्वविद्यातत्त्वज्ञाय नमः। ॐ महाबलपराक्रमाय नमः। ॐ कारागृहविमोचकानाय नमः। ॐ कारागृहविमोचकाय नमः। ॐ शृङ्खलाबन्धमोचकाय नमः। ॐ सागरोत्थारकाय नमः। ॐ प्राज्ञाय नमः। ॐ रामदूताय नमः। ॐ प्रतापवते नमः। ॐ वानराय नमः। ॐ केसरीसुताय नमः। ॐ सीताशोकनिवारणाय नमः। ॐ अञ्जनागर्भसम्भूताय नमः। ॐ बालार्कसदृशाननाय नमः। ॐ विभीषणप्रियकराय नमः। ॐ दशग्रीवकुलान्तकाय नमः। ॐ लक्ष्मणप्राणदात्रे नमः। ॐ वज्रकायाय नमः। ॐ महाद्युतये नमः। ॐ चिरञ्जीविने नमः। ॐ रामभक्ताय नमः। ॐ दैत्यकार्यविघातकाय नमः। ॐ अक्षहन्त्रे नमः। ॐ काञ्चनाभाय नमः। ॐ पञ्चवक्त्राय नमः। ॐ महातपसे नमः। ॐ लङ्किनीभञ्जनाय नमः। ॐ श्रीमते नमः। ॐ सिंहिकाप्राणभञ्जनाय नमः। ॐ गन्धमादनशैलस्थाय नमः। ॐ लङ्कापुरविदाहकाय नमः। ॐ सुग्रीवसचिवाय नमः। ॐ धीराय नमः। ॐ शूराय नमः। ॐ दैत्यकुलान्तकाय नमः। ॐ सुरार्चिताय नमः। ॐ महातेजसे नमः। ॐ रामचूडामणिप्रदाय नमः। ॐ कामरूपिणे नमः। ॐ पिङ्गळाक्षाय नमः। ॐ वार्धिमैनाकपूजितायै नमः। ॐ कबळीकृतमार्ताण्डमण्डलाय नमः। ॐ विजितेन्द्रियाय नमः। ॐ रामसुग्रीवसन्धात्रे नमः। ॐ अहिरावणमर्दनाय नमः। ॐ स्फटिकाभाय नमः। ॐ वागधीशाय नमः। ॐ नवव्याकृतिपण्डिताय नमः। ॐ चतुर्बाहवे नमः। ॐ दीनबन्धवे नमः। ॐ महात्मने नमः। ॐ भक्तवत्सलाय नमः। ॐ सञ्जीवननगाहत्रे नमः। ॐ शुचये नमः। ॐ वाग्मिने नमः। ॐ दृढव्रताय नमः। ॐ कालनेमिप्रमथनाय नमः। ॐ हरिमर्कटमर्कटाय नमः। ॐ धान्ताय नमः। ॐ शान्ताय नमः। ॐ प्रसन्नात्मने नमः। ॐ शतकण्ठमदापहृते नमः। ॐ योगिने नमः। ॐ रामकथालोलाय नमः। ॐ सीतान्वेषणपण्डिताय नमः। ॐ वज्रदंष्ट्राय नमः। ॐ वज्रनखाय नमः। ॐ रुद्रवीर्यसमुद्भवाय नमः। ॐ इन्द्रजित्प्रहीतामोघब्रह्मास्त्रविनिवारकाय नमः। ॐ पार्थध्वजाग्रसंहासिने नमः। ॐ शरपञ्चरभेदकाय नमः। ॐ दशबाहवे नमः। ॐ लोकपूज्याय नमः। ॐ जाम्बवत्प्रीतिवर्धनाय नमः। ॐ सीतासमेत श्रीरामपादसेवाधुरन्धराय नमः। इति आञ्जनेय अष्टोत्तरशतनामावली सम्पूर्णः।